देवताभ्यो नमः ब्राह्मणेभ्यो महाजनेभ्यो नमः ओम भूर्भुवस्सुवः वरुणाय नमः वरुणमावाहयामि ओम वरुणाय नमः सर्वोपचारार्थे अक्षतान् समर्पयामि ओम आसत्येन रजसा वर्तमानो निवेशयन्नं सम्मर्त्यञ्च हिरण्ययेन सवितार्थेन देवो याति भुवना विपश्यन्नो पृथ्वीदेवता सहित सूर्यग्रहाय नमः सूर्यग्रहमावाहयामि ओम आप्यायस्वतमेतवे विश्वरस्वमवृष्णयं भवाजस्य सङ्गते प्रत्यग्देवता सहित चन्द्रग्रहाय नमः चन्द्रग्रहमावाहयामि ओम अग्निर्मूर्धादिवः कगुत्पतिः पृथिव्या अयम् अवागुं रेतागुं सन्वति अधिदेवता प्रत्यग्देवता सहित अंगारकग्रहाय नमः अंगारकग्रहमावाहयामि ओम उद्बुद्धस्वाग्ने प्रतिदाकृत्येन विष्टापूर्ते सगंत्रते धामयन्त वनत्कृण्वत्पुष्पावतरय्यवान् मन्वादागं सेत्वै सन्तुमेतम् अधिदेवता प्रत्यग्देवता सहित बुधग्रहाय नमः बुधग्रहमावाहयामि ओम बृहस्पते अतियदर्यो आद्यमद्विभाजकृतमज्जनेषु यत्तीतयच्छपदर्थप्रदात तस्मात् चित्रमनन्धेहि चित्रम् प्रत्यग्देवता सहित बृहस्पतिग्रहाय नमः बृहस्पतिग्रहमावाहयामि ओम शुक्रन्ते अन्यज्य ददन्ते अन्यद्विषरूपे अहनीत्यौरिवासि विश्वामायापतिस्पधावो भद्रादे पूषन्यहराजरस्तु प्रत्यग्देवता सहित शुक्रग्रहाय नमः शुक्रग्रहमावाहयामि ओम शमग्निरग्निभिस्करच्छन्नस्तपति सूर्यः संवातो वात्परपापश्रितः अधिदेवता प्रत्यग्देवता सहित शनैश्चरग्रहाय नमः शनिग्रहमावाहयामि ओम कयानुस्मित्रा भवदूती सदा वृतस्सखा कयाधिष्ठया वृता अधिदेवता प्रत्यग्देवता सहित राहुग्रहाय नमः राहुग्रहमावाहयामि ओम केतुं गृह्णन्न केतवेपेशो पर्यावेशते शतधृता यथाः अधिदेवता प्रत्यग्देवता सहित केतुग्रहाय नमः केतुग्रहमावाहयामि स्थापयामि पूजयामि ओम गणपतये नमः ओम क्षेत्रपालकाय नमः ओम गणपतये नमः गणपतिमावाहयामि ओम क्षेत्रपालकाय नमः क्षेत्रपालकमावाहयामि अभयंकराय नमः अभयंकरमावाहयामि ओम वास्तुपुरुषाय नमः वास्तुपुरुषमावाहयामि ओम इंद्राय नमः इंद्रमावाहयामि ओम अग्नये नमः अग्निमावाहयामि ओम यमाय नमः यममावाहयामि ओम निरुतये नमः निरुतमावाहयामि ओम वरुणाय नमः वरुणमावाहयामि वायवे नमः वायुमावाहयामि ओम कुबेराय नमः कुबेरमावाहयामि ईशानाय नमः ईशानमावाहयामि ओम ऊर्ध्वपुरुषाय नमः ऊर्ध्वपुरुषमावाहयामि ओम पृथिव्यै नमः पृथिवीमावाहयामि स्थापयामि पूजयामि सहस्रीमावाहयामि ओम ब्रह्मणे नमः ब्रह्माणमावाहयामि ओम महालक्ष्मी नमः महालक्ष्मीमावाहयामि ओम विष्णवे नमः विष्णुमावाहयामि ओम रुद्राय नमः रुद्रमावाहयामि ओम गौरी नमः महागौरीमावाहयामि त्र्यम्बकरुद्रमावाहयामि ओम मृत्युञ्जयाय नमः मृत्युञ्जयमावाहयामि ओम आदित्याय नमः देवताभ्यो नमः सर्वोपचारादि अष्टदिक्पालक देवताभ्यो नमः ब्रह्मादि सात्पुण्यदेवताभ्यो नमः सर्वोपचारार्थे अक्षतान् समर्पयामि ओम वास्तो ओष्पदे प्रतिदाने यस्मान् स्वावेशो अनमेव भवानः यत्तेवगे प्रतिदन्नो दुष्पजन्न एतत्पदेशं चतुष्पदे वास्तुपुरुषाय नमः वास्तुपुरुषमावाहयामि ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम शङ्करशनाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अधोक्षदाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः आवाहतेभ्यो सर्वेभ्यो देवताभ्यो नमः सर्वोपचारार्थे अक्षतान् समर्पयामि नारिकेल नैवेद्यं निवेदयामि ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं तत्तेन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि स्वाहा ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम समानाय स्वाहा आवाहितेभ्यो सर्वेभ्यो देवताभ्यो नमः सर्वेभ्यो देवताभ्यो नमः
సర్వోపచార పూజాం సమర్పయామి. అథ నీరాజనం ఓం హిరణ్యపాత్రం మహో పూర్ణం దదాతి వసవ్యోసానీతి యదా బ్రహ్మణ ఉపహరతి ఏకదైవ యజమాన ఆయుస్తేజో దధాతి. నీరాజనం సమర్పయామి నమస్కరోమి ఆచమనీయం సమర్పయామి. రామదూత హనుమానికి అయినా అందరూ లోపలికి దిగాలి. జాగ్రత్తగా ఒక్కొక్కరు తీసుకోండి. అది మంచి పని. తీసుకోండి, ఇది ఒకటి తీసుకోండి లోపలికి. లోపల ఒక ఇద్దరు ఉండి అందుకోవాలి. రైట్ సదరం చేయకండి, సదరంగా చేయకండి. అది తీసుకోండి. చేయగలరు కమ్మా, ఇబ్బంది ఆమెకేమన్నా? హలో వెనక నుంచి దిగితే ఇబ్బంది లేదమ్మా. ఇది దిగండి, ఇద్దరు దిగండి. హలో ఇట్లా వెనక నుంచి దిగండి.